ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य प्रकृतिभावसहिते अच्सन्धिप्रकरणे भवामः। अस्य प्रकरणस्य तत्र 58 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं यद्यत् पठितवन्तः तद् एकवारं स्मरामः। अस्माभिः गतपाठे अप्लुतवदुपस्थिते इति सूत्रमादाय चिन्तनं कृतम्। तत्र उपस्थितशब्दः नाम अनार्षः इति शब्दः भवति। तस्मिन् परतः तत्र तस्मिन् परतः पूर्वं यः भवति प्लुतः, सः प्लुतः अप्लुतवत्वं प्राप्नोति। तेन सुश्लोक इति इत्यवस्थायां पदकारैः यः अनार्षः इति शब्दः पठितः भवति पदपाठवेलायां वेदमन्त्राणां, तादृश इति शब्दे परतः प्रकृतिभावः न भवति, अपि तु तत्र सन्धिः एव भवति। अतः तत्र सुश्लोकेति इति प्रकृतिभावाभावात् सन्धियुक्तं रूपं लभ्यते। ततः अस्मिन् सूत्रे वत्करणं किमर्थं कृतम् इत्यपि अस्माभिः अग्रे पठितं ज्ञातं। तत्र अस्माभिः ज्ञातं यत् प्लुतः नाम अप्लुतवद् नाम तत्र अप्लुतवद् भावः एव भवति। यदि तु अप्लुतः इत्येव उच्येत, वत् ग्रहणं न क्रियेत, तर्हि सर्वात्मना प्लुतस्य अप्लुतत्वमेव विधीयेत। तेन अग्नि इति यत्र प्लुताश्रितः प्रकृतिभावः अपि भवति, प्रगृह्याश्रितः प्रकृतिभावः अपि भवति, तत्र प्रगृह्याश्रये प्रकृतिभावे सति प्लुतस्य श्रवणं न स्यात्। अतः ततः नाम अग्नि इति इत्यस्मिन् प्रयोगे प्लुतः सर्वात्मना एव अपाकृतः भवतु इति न भवेत् इति एतदर्थं तत्र वत्करणं कृतम्। अन्यथा प्रगृह्याश्रिते प्रकृतिभावे अग्नि इति इत्यवस्थायां प्लुतस्य श्रवणमेव न स्यात्, अग्नि इति स्यात्, अग्नि इति स्यात्। अतः तत्र प्लुतस्य दर्शनं श्रवणं वा अपि अपेक्षितं, प्रकृतिभावः अपि अपेक्षितः। प्रकृतिभावस्तु प्रगृह्यत्वम् आश्रित्य प्रवृत्तः, प्लुतः तत्र विद्यते, परन्तु सः अप्लुतवत् वर्तते, न तु ततः प्लुतस्य सर्वात्मना अपाकरणमेव जातं वर्तते। विषयः एषः गतपाठे अस्माभिः विस्तरेण चर्चितः। व्याख्यायां गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः च इत्थम् आसीत्: वत्करणे तु प्लुतकार्यस्य प्रकृतिभावस्य एव निवृत्तिर्गम्यते, न तु प्लुतस्यापि इति नोक्तदोषः इत्यर्थः इति अन्तिमा पङ्क्तिः आसीत्। तत्र व्याख्यापूर्वकमपि अस्माभिः समन्वयनं कृतम्, अपि च सरलतयापि मूलस्य पङ्क्तिम् अवगन्तुं यत्नः कृतः।
एतावान् विशेषः अस्माभिः गतपाठे 58 पाठे पठितः। अधुना तावत् प्रकृतिभावसहितस्य अच्सन्धिप्रकरणस्य तत्र 59 पाठः आरब्धः भवति, अथवा 59तमः पाठः आरब्धः भवति। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठनीयम् अस्ति। तद् अग्रिमं सूत्रम् इत्थं भवति: ईचाक्रवर्मणस्य इति। तत्र ई इति प्रथमं पदं वर्तते। तच्च प्रथमं पदं लुप्तप्रथमाकं भवति। अर्थात् प्रथमायाः तत्र लुक् अस्ति, लोपः जातः भवति। विभक्तिलोपः नायम् अस्माकं कृते नूतनः, पूर्वमपि पठितः श्रुतः च वर्तते। अ अ इति सूत्रादारभ्य एव तत्र तत्र मध्ये मध्ये शृण्वन्तः स्मः एव। ततश्च चाक्रवर्मणस्य इति अग्रिमं पदं भवति। इदं पदं तावत् षष्ठीविभक्तेः एकवचनान्तं भवति। समीचीनम्। अत्र अप्लुतवदुपस्थिते इत्यस्मात् गतात् सूत्रात् अप्लुतवत् इत्यस्य पदस्य अनुवर्तनं भवति। अपि च अचि इत्यस्यापि पदस्य अनुवर्तनं भवति। तत्र अचि इत्यस्य अनुवर्तनं तत्र इको यणचि इत्यस्मात् भवति। अस्तु, व्याख्यातारम् अनुसरामः। किं कथयति ई इति प्लुतस्य लुप्तप्रथमाविभक्तिको निर्देशः। नाम अत्र प्रथमाविभक्तिः अस्ति, तदुक्तमेव। अग्रे आगच्छन्तु। उपस्थिते इति अस्वरितत्वान् निवृत्तं। कोऽर्थः? नाम यस्य अनुवर्तनं भवति, अधिकारो वा भवति, तस्य स्वरितत्वं खलु अस्माभिः उच्यते। स्वरितेनाधिकारः। अनुवृत्तिः अपि एकप्रकारिका अधिकाररूपा एव भवति। अतः अनुवृत्तयः अधिकाराः वा तत्र स्वरितचिह्नेन ज्ञायन्ते। परन्तु प्राक्तनसूत्रे उपस्थिते इत्यत्र स्वरितचिह्नं नास्ति, तस्य अस्वरितत्वं वर्तते। अतः अस्वरितत्वादेव उपस्थिते इत्यस्य अनुवर्तनम् अत्र न भवति। अप्लुतवदित्यनुवर्तते। अप्लुतवदित्यस्य तु अनुवृत्तिः भवत्येव स्वरितत्वात्। समीचीनम्। अग्रे कथयति इको यणचि इत्यतः अचि इत्यनुवर्तते। अत्रैव पादे इतः प्राक्तनेषु सूत्रेषु इको यणचि इत्यपि पठितं। तस्मात् तत्र अचि इत्यस्य पदस्य अनुवर्तनं भवति। कथयति अग्रे, सूत्रार्थं कथयति सरलतया। चाक्रवर्मणमुनेः मते कश्चन चक्रवर्मा ऋषिः अथवा मुनिः, तस्य अपत्यं चाक्रवर्मणः, सः अपि मुनिः, व्याकरणस्य प्रवर्तकः च। कथयति यथा अस्माकं पाणिनिः महोदयः वर्तते तद्वत्। कथयति चाक्रवर्मणमुनेः मते ईकारः अचिपरे अप्लुतवद्भवति।
इदानीमत्र प्लुतस्य इकारस्य विषये अत्र उच्यमानं वर्तते। नाम प्लुतः सः इकारः यः वर्तते सः अचिपरतः अप्लुतवत् भवति। अत्रापि वत् ग्रहणं वर्तते, यतः अप्लुतवत् इत्यस्य पदस्य अनुवर्तनम् अत्र अस्ति। तेन वत् ग्रहणेन किं ज्ञातम् अस्माभिः, नाम सर्वात्मना प्लुतस्य अपाकरणं न भवति, परन्तु तस्य स्थाने अप्लुतवद्भावमात्रं भवति। समीचीनं। कथयति अग्रे, न त्वन्यमते इत्यर्थः, अन्येषां मते तु इदं न भवति इति। नाम चाक्रवर्मणस्य मते एव भवति। अतः चाक्रवर्मणऋषिणा उक्तत्वात् अन्यैश्च अनुक्तत्वात् अत्र विकल्पः उपस्थितः भवति इति ज्ञातव्यम्। तदाह किमाह अग्रे पश्यन्तु। प्लुतः अचिपरे अप्लुतवद् वा इत्युच्यते। नाम मूले पश्यन्तु, ईकारः प्लुतः, मूले ईकारः इत्यपि उक्तम् अस्ति, यथा सूत्रे अस्ति तत् मूले। ईकारः प्लुतः अचिपरे प्लुतवद् वा स्यात्, नाम विकल्पेन अप्लुतवद्भावं प्राप्नोति इति। अयं सूत्रार्थः। इदानीम् उदाहरणं प्रविशामः। किं कथयति उदाहरणे पश्यन्तु। चिनु हि इदं, नैव, एषः द्वितीयम् उदाहरणं स्वीकृत्य आरब्धवान् कः, ग्रन्थकारः। अस्माभिः ततः पूर्वम् अन्यदुदाहरणमपि साधनीयं वर्तते। किमस्ति पश्यन्तु। चिनुहि इति, तत्र चिनुहि इत्यत्र हि इत्यस्य प्लुतत्वं वर्तते। वस्तुतः चिनु इति एकं पदं, हि इति अपरं पदं। चिनु इति चियचयने इति धातोः लोट्लकारे मध्यमपुरुषे एकवचने भवति क्रियापदं, परन्तु तद्विषये व्याख्याता अग्रिम उदाहरणस्य प्रस्तुतिवेलायां कथयिष्यति। तर्हि पश्यन्तु, चिनुहि इत्यत्र इकारः प्लुतः वर्तते, चिनुहि इति। चिनुहि इति इत्यवस्थायाम् अयं यः प्लुतः अत्र श्रूयते, दृश्यते वा, सः विकल्पेन अप्लुतवत्वं प्राप्नोति। अतः यत्र तु यस्मिन् पक्षे अप्लुतवद्भावः भवति तत्र सन्धिः सावकाशः अर्थात् सवर्णदीर्घः भवत्येव। अतः चिनुहीति इति रूपं तत्र सिद्धं भवति। पक्षे यत्र सः प्लुतः तथैव तिष्ठति, अप्लुतवद्भावं न प्राप्नोति, तत्र तु चिनुहि इत्येवमेव तत्र रूपम् उपतिष्ठते, अथवा रूपम् उदाहरणं भवति। तर्हि भवन्तः चिन्तयेयुः, चिनुहि इत्यत्र तु ह्रस्वः इकारः अस्ति, हि इति। सूत्रे तु प्रथमं पदम् ई इति प्लुतत्वेन श्रूयते इति चेत् तत्र प्लुतविधानं यः ह्रस्वत्वेन श्रूयमाणः वर्तते स्वरः, तस्य स्थाने अपि भवितुम् अर्हति। अतः तत्र उच्चारणसौकर्यार्थं सूत्रे तु ई इत्युक्तम्। उदाहरणे तावत् चिनुहि इत्यत्र दृश्यते सः ह्रस्वः इकारः। कुतः? यतः हि इति अव्ययम् एकं वर्तते, परन्तु
सः तस्य प्लुतविधानं क्रियते। प्लुतविधानमपि अग्रे वक्ष्यते केन सूत्रेण इति। विभाषापृष्ठप्रतिवचने हेः इति अग्रे आगमिष्यति। अतः तस्य प्लुतविधानानन्तरं प्लुतमात्रारूपेण श्रवणं भवति इति। अतः चिनुहि इति एवं रीत्या तत्र प्लुतपक्षे रूपं भवति इति अस्माभिः ज्ञातव्यम्। ततः द्वितीयस्य उदाहरणस्य सन्दर्भमादाय कथयति अग्रे व्याख्याता। किं कथयति पश्यन्तु। चिनुहि इदम् इति, अर्थात् पुस्तके अपि द्वितीयम् इदम् उदाहरणम् उक्तम् अस्ति खलु। कथयति किं मया कर्तव्यम् इति पृष्टस्य इदं प्रतिवचनम्। किं प्रतिवचनम् अस्ति? उदाहरणं किम् अस्ति? चिनुहि इदम् अथवा चिनुहि इदम् इति। अर्थात् तत्र द्वौ जनौ उद्याने स्तः। तयोः एकः उद्यानाधीशः वर्तते, अर्थात् उद्यानस्य स्वामी वर्तते। अपरः तस्य कश्चन सुहृद् वर्तते। ताभ्याम् उद्याने भ्रमणं क्रियमाणं वर्तते। तदा वृक्षस्य समीपे स्थित्वा मित्रं पृच्छति उद्यानाधीशं, भोः मया किं कर्तव्यम् अत्र वृक्षस्य समीपे मया किं कर्तव्यं? तर्हि तस्य कृते तेन एवं पृच्छ्यते। तस्य पृष्टस्य इदं प्रतिवचनं भवति। किं? चिनुहि इदं नाम इदम् अत्र अयं नाम पुष्पाणां समाहारः समूहः अत्र दृश्यते, अथवा एतत् पुष्पजातं समग्रं त्वं चिनु, अर्थात् अस्य चयनं कुरु। चयने इति धातुः भवति तत्र। अतः कस्यचित् केनचित् पृष्टस्य इदं प्रतिवचनं भवति इत्यर्थः। समीचीनं। तत्र कथयति चिनु इति लोडन्तं पूर्वमुक्तमेव। कथयति उतश्च प्रत्ययात् इति हेर्लुक् नाम चीयचयने इति धातोः स च स्वादिगणस्थः धातुः भवति। स्वादिभ्यः श्नुः इति विकरणप्रत्ययः भवति। श्नु इत्यस्य नु अवशिष्यते। चीनु सिप् इति प्रत्ययः भवति लोटि। सिप् स्थाने सेर्यपिच्च इत्यनेन हि इति आदेशः भवति। चिनु हि तत्र अग्रे चिनु हि इति भवति। चिनु हि इत्यवस्थायां कथयति सूत्रं व्याख्याता उतश्च प्रत्ययात् इति हेर्लुक् नाम हि इत्यस्य लुग् एव भवति, लोपः भवति। अतः किम् अवशिष्यते? चिनु इत्येव अवशिष्यते। समीचीनं। तच्च इदम् अस्माभिः निङन्तप्रकरणपठनसमये इतोपि विस्तरेण स्फुटीकरिष्यते। अग्रे कथयति हि इति तु अव्ययम्। हि इति अव्ययं नाम हि इति पृथक् अव्ययं वर्तते इति। तत्र क्रियापदेन अनन्तरं वस्तुतः किञ्चित् तत्र असंहिता भवेत्। नाम उदाहरणे मेलयित्वा एव लिखितम् अस्ति, नाम संहितया एव लिखितवान् अस्ति। चिनु हि इति मेलनं कृत्वैव लिखितवान् अस्ति। चिनु एतदनन्तरं किञ्चित् असंहिता अर्थात् स्पेस् किञ्चित् भवतु, ततः चिनु हि इदम् इति एवं रीत्या तत्र पाठः कर्तव्यः वस्तुतः। अन्यथा किं चिनु हि इति एकं समग्रमेव पदं स्यात् वा इति तत्र
भ्रमः जायेत लेखितुः। परन्तु पुस्तकेषु एवमपि पाठः दृश्यते, नाम असंहितायुक्तः पाठः अपि अस्मिन् विषये दृश्यते। सः पाठः तु चिन्तनीयः भवतु। वृत्तौ अथवा प्रथमावृत्तौ तत्र असंहितया एव पाठः दृश्यमानः वर्तते, अर्थात् मध्ये तत्र स्पेस् अस्ति, आङ्ग्लभाषायां कथयामः खलु स्पेस् इति। भवतु, कथयति चिनु इत्यतः प्राक् देवदत्ता इति अध्याहार्यम्। नाम कस्यचित् सम्बोधनं कर्तव्यम्, अस्माकं मित्रादिकम् अथवा उद्यानाधीशस्य कश्चन सुहृत् यदि अस्ति तर्हि तत्र देवदत्ता इति चिनु, देवदत्ता चिनु हि इदम् एवं रीत्या, अथवा देवदत्ता चिनु हि इदम् इति। ततः पूर्वमेका पङ्क्तिः मया त्यक्ता खलु, विभाषा पृष्ठप्रतिवचने हे हे इति सूत्रम् अग्रे पठिष्यते अस्माभिः। एतेन विकल्पेन हि इत्यस्य विकल्पेन प्लुतविधानं भवति इति। अस्तु, कथयति चिनु इत्यतः प्राग् देवदत्त इति अध्याहार्यम्। अस्याः पङ्क्तेः विषये उक्तम्। अग्रे कथयति इदम् इति तु वाक्यान्तरस्थम्। नाम इदम् इति तु वाक्यान्तरस्थं वस्तुतः। मया पूर्वं किमुक्तं, चिनु हि इदं चिनु इति अन्वयः न। इदम् इति तु अन्यस्य कस्यचित् वाक्यस्य प्रथमं पदम् अस्ति इति कथयति। इदम् इति तु वाक्यान्तरस्थं, नाम अन्यस्मिन् वाक्ये तिष्ठति यत् पदं तत्पदं वाक्यान्तरस्थम् इति। नाम चिनु हि इदम् इति समग्रं वाक्यं नास्ति इति भ्रमं वारयन्नस्ति। नाम चिनु हि अथवा चिनु हि इति एकं वाक्यं वर्तते, ततः परम् इदम् इति वाक्यान्तरम् आरभ्यते इत्यर्थः। कथयति न तु चिनु इत्यनेन एकवाक्यताम् आपन्नम् इति। नाम इदम् इति पदं चिनु इत्यनेन सह चिनु इत्यस्मिन् पदे अन्वयं न भजते, अतः चिनु हि इदम् इति समग्रमपि एकमेव वाक्यम् अस्ति इति तु न चिन्तनीयम् इत्युच्यते। कथयति अन्यथा, नाम कुतः एवं रीत्या विचार्यमाणम् अस्ति तत्र कथयति अन्यथा वाक्यस्य टेः इत्यधिकारात् हि शब्दे इकारस्य प्लुतः न स्यात् इत्युच्यते। नाम वाक्यस्य टेः प्लुतः उदात्तः, नाम वाक्यस्य अन्तिमं यत् पदं तस्य च यः टिः तस्य प्लुतः भवति इति एतावता अस्माभिः पूर्वं विवरणेन ज्ञातं खलु। तर्हि तथा यदि चिनु हि इदम् इति यदि समग्रम् एतावतां पदानां यदि वाक्यत्वं स्वीक्रियेत तर्हि तु चिनु हि इति पदं वाक्यस्य अन्ते तु न लब्धं। वाक्यस्य अन्ते तु इदम् इति पदं लभ्यते, अतः अत्र उच्यते चिनु हि इति एकं वाक्यम् इदम् इत्यतः वाक्यान्तरम् आरभ्यते। तर्हि भवतां मनसि अत्र जिज्ञासा अपरा अपि स्यात्, का? यदि इदम् इति वाक्यान्तरं तर्हि मध्ये पूर्णविरामः कुतः न? लिप्यां लिख्यते खलु अस्माभिः पूर्णविरामः इति चेत् पूर्णविरामः नास्ति चेदपि पूर्णविरामं विनापि वाक्यपरिसमाप्तिः भवति। कुतः? विरामोऽवसानम् अस्माकं सविधे तु नियमः अस्ति, अवसानं विरामः भवति। नाम पूर्ववाक्यगतविवक्षा चिनु हि एतावत् पर्यन्तं यदि समाप्ता देवदत्ता चिनु हि इति, तत्र अवसानत्वम् अस्माभिः विवक्षितं। तर्हि ततः अनन्तरं पूर्णविरामः स्थापनीयः न वा स्थापनीयः, लेखनीयः न वा लेखनीयः इति अस्माकं नियमः नास्ति।
सः नियमः तु पश्चात् लब्धः नाम व्याकरणातिरिक्तः सः कश्चन नियमः विरामद्योतनपरकः। एवमेव अर्धविरामः, विरामः एतेषां सर्वेषामपि पाणिनीयशास्त्रे साक्षात् नाम चिह्नाकृतिरूपेण उल्लेखः न कृतः वर्तते। अतः वाक्यपरिसमाप्तिसमये पूर्णविरामः स्थापनीयः एव इति नास्ति। अतः एव भवन्तः कदाचित् अतिप्राचीनाः मातृकाः अर्थात् मेन्युस्क्रिप्ट्स् उत्थाप्य पश्यन्ति चेत् तत्र क्वापि अर्धविरामः न भवति, क्वापि पूर्णविरामः न भवति। एवं खलु, सर्वमपि संयुक्तमेव भाति। परन्तु तदा विद्वांसः तद्ग्रन्थं पठन्तः तद्ग्रन्थस्य विवक्षां सूक्ष्मेक्षिकया जानन्तः क्व अवसानम् अस्ति, क्व अर्धविरामः वर्तते, तत्सर्वं स्वबुद्ध्या एव विवेकं कुर्वन्ति स्म। अग्रे अग्रे मानवेन तानि चिह्नानि अपि कल्पितानि, सरलता यथा स्यात् अवगमने तथा तेषामपि चिह्नानां तत्र तत्र आविष्कारः कृतः। अस्माभिः पूर्णविरामेन वस्तुतः यद् ज्ञायते तद् विरामोऽवसानमिति पारिभाषिकेण नियमेन अपि ज्ञायते। समीचीनम्। अतः इदम् इति वाक्यान्तरं चिन्तनीयम्। अतः इदम् इति परतः स्वरः लभ्यते खलु, स्वरः लभ्यते इति कृत्वा तत्र प्लुतः यः वर्तते तस्य अप्लुतवद्भावः ईचाक्रवर्मणस्य इत्यनेन क्रियते इत्यर्थः। समीचीनम्। इदानीम् अग्रे कथयति। उभयत्रेति तद्मूले अस्ति, मूले पश्यन्तु। उभयत्र विभाषेयम्। उभयत्र विभाषाविषये अस्माभिः न वेति विभाषा इत्यत्र विस्तरेण चर्चा कृता आसीत्, भवन्तः स्मरन्ति। कथयति इति शब्दे परतः नित्यतया प्राप्ते, केन अप्लुतवदुपस्थिते, नाम इति शब्दः यदा परतः भवति तदा नित्यतया प्राप्तिः जायमाना आसीत् अप्लुतवदुपस्थिते इत्यनेन अप्लुतवद्भावस्य। परन्तु प्रकृते इकारः अप्लुतवद्विधेयः यदि, तर्हि सः इति शब्दे परे अपि विकल्पेन भवतु। एतदर्थम् एषा विभाषा कथयति तदन्यत्र नाम तस्मात् अन्यत्र। तस्मात् कस्मात् अन्यत्र अर्थात् इति शब्दात् अन्यत्र अथवा इति शब्दात् भिन्नः शब्दः यः परतः वर्तते, यथा इदम् इति अस्ति। कथयति तदन्यत्र अप्राप्ते। इदं यदि शब्दः प्लुतात् परतः अस्ति तर्हि अप्लुतवदुपस्थिते इत्यनेन सूत्रेण अप्लुतवद्भावः भवितुमर्हति वा? न। कुतः न? यतः परतः इति शब्दः नास्ति, परतः तु इदम् इति शब्दः वर्तते। अतः तत्र अप्राप्ते। अतः प्राप्ते अपि विकल्पः क्व चिनुहि इदं चिनुहि इति। कस्मिन् प्राप्ते? अप्लुतवद्भावे प्राप्ते इत्यर्थः। अप्लुतवद्भावे प्राप्ते अपि विकल्पः, अपि च चिनुहि इदम् इत्यत्र अप्लुतवद्भावस्य अप्राप्तेऽपि विकल्पः भवतु इति। एतदर्थम् एषा या विभाषा आरब्धा वर्तते सा विभाषा उभयत्र विभाषा इत्युच्यते। समीचीनम्। मन्ये तत्र न वेति विभाषा इत्यत्र पठितः यः विषयः सः भवतां स्मृतः अभूत्। तत्र किञ्चित् दार्ढ्यम् इतोपि आगतं स्यात्। अग्रेपि यथा यथा उभयत्र विभाषायाः चर्चा भविष्यति भवन्तः झटित्येव अवगन्तुं शक्ष्यन्ति इति। अग्रे कथयति विभाषाशब्दस्तु अव्ययम् इति न भ्रमितव्यम्।
नाम विभाषाशब्दः अव्ययं नास्ति भोः। कुतः कथयति? गुरोश्च हलः क्षन्तव्यः कथयति न वेति विभाषायाम् इति भाष्यप्रयोगात्। नाम भाष्ये न वेति विभाषायां, यद्यपि सूत्रमस्ति न वेति विभाषा, परन्तु भाष्ये क्वचित् कस्मिंश्चित् प्रसङ्गे न वेति विभाषायां यथा आकारान्तस्य सप्तम्यन्तं प्रयुज्यते किल, तद्वत् विभाषायाम् इति सप्तम्यन्तं भाष्ये प्रयुक्तं वर्तते। अतः अत्र अस्माभिः इदम् अव्ययम् अस्ति इति तु शङ्का न कर्तव्या। भवतु। आम्, अव्ययत्वस्य शङ्का कुतः जायते? किं बीजं तत्र? तत्तु अग्रे अग्रे स्पष्टीभविष्यति वाक्येषु। तत्रापि अनव्ययत्वस्य परिहारः करिष्यते। सद्यः विभाषा इति अव्ययं नास्ति इति बुद्धौ चिन्तनीयम्। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययम् उच्यते। विभक्तिप्रतिरूपकम् अव्ययं च किं? तद् अस्माभिः एतदनन्तरं प्रकरणं पठिष्यते खलु, षड्लिङ्गप्रकरणं। तदनन्तरम् एकं लघुप्रकरणं पठिष्यते, अव्ययप्रकरणं। तस्मिन् प्रकरणे ज्ञास्यते यत् विभक्तिप्रतिरूपकाणि अव्ययानि कीदृशानि भवन्ति इति। समीचीनम्। ततः अग्रे कथयति विभाष्यते विकल्प्यते इति विभाषा। व्युत्पत्तिः उच्यते कस्याः? विभाषा इत्यस्य। विस्तरेण तु अस्माभिः न वेति विभाषा इत्यत्र पठितमेव अस्ति। तत्र वि उपसर्गपूर्वकात् भाषव्यक्तायां वाचि इति धातोः कथयति अग्रे व्याख्याता गुरोश्च हलः इत्यप्रत्ययः। नाम गुरोश्च हलः इत्यनेन सूत्रेण अ इति प्रत्ययः भवति। अतः तत्र विभाष विभाष अदन्तत्वात् टाप् भवति। विभाष आ सवर्णदीर्घे सति विभाषा सुप्रत्ययः, तस्य हल्ङ्यादिना लोपः भवति। हल्ङ्यादिना लोपः अर्थात् हल्ङ्याभ्यो दीर्घात् स्युतिः सत्प्रुक्तं हल् इति एकं सूत्रम् अग्रे पठिष्यते, तेन लोपः भवति इत्यर्थः। अतः विभाषा इति रूपं सिद्ध्यति। लिखञ्च अस्ति, पश्यन्तु, टाप् इति, नाम टाप् भवति इत्यर्थः। समीचीनम्। इदानीम् अग्रे अस्माभिः प्रगृह्यप्रपञ्चं प्रवेष्टव्यं वर्तते। नाम प्रगृह्यसंज्ञा केषां भवति इति ज्ञातव्यं वर्तते। यतो हि भवन्तस्तत्र जानन्ति यत् प्लुतप्रगृह्याः अचिनित्यम् इति सूत्रेण अस्माभिः प्रपञ्चनम् आरब्धं वर्तते। अर्थात् प्रकृतिभावस्य विवरणम् आरब्धं वर्तते। अतः प्लुताः प्रगृह्याश्च वक्ष्यन्ते इति तत्र उक्तम्। तर्हि प्लुतसंज्ञकाः ये भवन्ति तेषु कतिपयप्लुतसंज्ञकाः तु अस्माभिः ज्ञाताः। समीचीनम्। तत्रापि त्रिपाद्यां नाम अष्टमाध्याये विद्यते प्लुतविधानं यत्, तत् प्लुतविधानं पुरस्कृत्य अस्माभिः तत्र कानिचन सूत्राणि दृष्टानि। प्लुतविधानसम्बद्धा काचित् विशिष्टा व्यवस्था अन्या अपि अस्माभिः दृष्टा। सम्यक्। एकः विषयः सद्यः सामान्यतया सम्पन्नः। अपरः विषयः
संज्ञायाः वर्तते। यतः प्लुतप्रगृह्य अचिनित्यम् इति प्रकृतिभावविधायकेन सूत्रेण उक्तम् अस्ति। प्रगृह्यसंज्ञकाः ये सन्ति तेभ्यः परतः यदि अच् भवति तदा अपि तत्र प्रकृतिभावः भवति, अर्थात् सन्धिर्न भवति इत्यर्थः। अतः इदानीम् अस्माभिः अग्रे कानिचन सूत्राणि प्रगृह्यसंज्ञकानि पठनीयानि वर्तन्ते। समीचीनं। तदर्थम् इदानीं तत्र अष्टाध्याय्याः प्रथमः अध्यायः प्रथमश्च पादः प्रवेष्टव्यः। तत्र पश्यन्तु, सूत्रम् अस्ति प्रगृह्य प्रकरणं कुतः आरब्धं भवति। प्रकरणानि केवलं कौमुद्यामेव न सन्ति, वस्तुतः मुख्यानि प्रकरणानि तु अष्टाध्याय्यामेव सन्ति। अतः मया सर्वदा उच्यते, कौमुदीपठनसमये वयं कौमुदीं न अष्टाध्यायीं पठन्तः स्मः इति बुद्धिं कृत्वा पठनीयं। पश्यन्तु, अष्टाध्याय्यां तत्र प्रगृह्यसंज्ञा प्रकरणमेव वर्तते। किं सूत्रमस्ति? 11 सूत्रमस्ति। ईदोदे द्विवचनं प्रगृह्यम् इतः आरभ्य अग्रे अधसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उञः ईदूतौ च सप्तम्यर्थे इति एतावत् सूत्रपर्यन्तम् अस्माभिः तत्र प्रगृह्यसंज्ञाविधायकानि सूत्राणि अथवा प्रगृह्यसंज्ञायाः विधानं पठनीयं वर्तते क्रमशः। अतः प्रगृह्यसंज्ञकानां ज्ञानम् अस्माकं जायमानं भविष्यति। तथा तथा वयं तान् प्रयोगान् अपि द्रक्ष्यामः, येषु अच् परतः भवति। अच् परतः नास्ति चेदपि स्वयमपि उदाहरणानि कल्पयितुं शक्नुमः। यत्र प्रगृह्यसंज्ञकात् परतः कश्चन अच् भवति तत्र वयं सन्धेः अभावं प्रतिपादयितुं शक्नुमः। अस्तु, सूत्रं प्रथमम् ईदोदे द्विवचनं प्रगृह्यम् इति। सूत्रस्य पदच्छेदः। सूत्रे प्रथमं पदं भवति ईदोदेत् इति। तत्र प्रथमा विभक्तिः भवति, एकवचनं च भवति। द्वितीयं पदं भवति द्विवचनं। द्विवचनम् इत्यत्रापि प्रथमा विभक्तिः एकवचनं च भवति। तृतीयं पदं भवति प्रगृह्यम् इति। प्रगृह्यम् इत्यत्रापि प्रथमा विभक्तिः एकवचनं च भवति। समीचीनम्। एवञ्च त्रिषु अपि पदेषु प्रथमा विभक्तिः एकवचनमेव वर्तते। सम्यक्। अत्र मुख्यतया अस्माभिः प्रगृह्यं किम् इति ज्ञातव्यं वर्तते। तर्हि प्रगृह्यं भवति द्विवचनं यत् ईदुदेत् तत् सूत्रार्थकरणसमये इतोपि विषयः स्पष्टतां यास्यति। प्रकृतसूत्रं प्रति अनुवृत्त्या किमपि ग्राह्यम् इति नास्ति। सूत्रे एव सूत्रार्थः सन्निहितः वर्तते। इतः आरभ्य तदेव 12 सूत्रं नाम प्रगृह्यम् इत्यस्य अनुवर्तनं 18 सूत्रं यावत् यास्यति अग्रे। नाम ईदूतौ च सप्तम्यर्थे एतावत् पर्यन्तं प्रगृह्यम् एतस्य अनुवर्तनं भविष्यति। अतः इतः उत्तरसूत्रेषु अपि केषुचित् प्रगृह्यम् इत्यस्य पदस्य अस्माभिः स्वीकारः करिष्यते। भवतु नाम व्याख्यातारम् अनुसरामः। किं कथयति? सूत्रार्थः ज्ञातव्यः अस्ति।
कथयति ईच्च ऊच्च एच्च इति समाहारद्वन्द्वः क्व क्व अर्थात् कुत्र क्व प्रथमे पदे तस्य विग्रहः खलु कर्तव्यः। तर्हि कथं विग्रहः क्रियते? पश्यन्तु व्याख्यानं ध्यानेन। ईच्च अर्थात् ईत् च, तत्र सन्धिवशात् ईत् इत्यत्र यः तकारः वर्तते तव्यञ्जनं तस्यापि चकारः जातः वर्तते। वस्तुतः किमस्ति तत्? ईत् च, तत्र च्युत्वं भवति, तदस्माभिः हलसन्धिप्रकरणे पठिष्यते। ततः ऊत् च अथवा ऊच्च सन्धिं कृत्वा वदामः तर्हि ऊच्च। ततः एच्च एच्च अर्थात् एत् च। समीचीनं। पश्यन्तु, त्रयः विषयाः अत्र विवक्षिताः वर्तन्ते। विवक्षिताः अर्थात् वक्तुम् इष्टाः वर्तन्ते। इ ऊ ए इति सर्वत्र च तपरकरणं कृतम् अस्ति इत्यपि भवन्तः पश्यन्तु। अर्थात् इ इत्यस्य एव ग्रहणं भविष्यति, प्लुतस्य वा ह्रस्वस्य ग्रहणं न भविष्यति। ऊत् अर्थात् ऊ इत्यस्य एव ग्रहणं भविष्यति, प्लुतस्य वा ह्रस्वस्य ग्रहणं न भविष्यति। एत् एत अर्थात् ए इत्यस्य एव ग्रहणं भविष्यति, ऐ इत्यस्य ग्रहणम् अथवा ऐ इत्यस्य ग्रहणं न क्षन्तव्यः, ए इति प्लुतस्य वा ग्रहणं न भविष्यति। तपरस्तत्कालस्य इति सूत्रं वयं स्मरामः। तपरकरणस्य प्रयोजनं जानीमः सामान्येन किं विशेषः अपि तत्र पठितः, परन्तु सामान्येन तु जानीमः एव यत् समकालस्य एव संज्ञा भवति, तेन षण्णां संज्ञा सा भवति इति उच्यते। समीचीनं। ततः अत्र समाहारद्वन्द्वः वर्तते। समाहारद्वन्द्वे एकवचनं नपुंसकलिङ्गम् एव भवति। विशिष्टाः काश्चन व्यवस्थाः भवन्ति, यासु अवस्थासु तत्र पुंलिङ्गं स्त्रीलिङ्गमपि भवतु नाम। एवं तर्हि ईदुदेत् इति यद्वर्तते तद् एकमेव पदं समाहारद्वन्द्वः तत्र वर्तते, नपुंसकलिङ्गे च तद् भवति। द्विवचनं प्रगृह्यम् इति इमानि सर्वाणि अपि पदानि नपुंसकलिङ्गस्थानि वर्तन्ते। अग्रे व्याख्याता कथयति ईदुदेदिति द्विवचनविशेषणत्वात् तत्र तदन्तविधिः इति द्विवचनम् इति पठितम् अस्ति खलु सूत्रे। तद् विशेष्यं, विशेषणं किम्? ईदुदेत् इति। अतः प्रकृते सूत्रे एव विशेष्यमपि लब्धं, विशेषणमपि लब्धम्। अतः तदन्तविधिं वयं जानीमः। संज्ञाप्रकरणे येन विधिस्तदन्तस्य इति सूत्रपठनसमये तदन्तविधिः अस्माभिः सूक्ष्मतया चिन्तितः वर्तते। अतः इदानीं सूत्रार्थकरणसमये एव तस्य तदन्तविधेः अस्माभिः उपयोगः कर्तव्यः अस्ति। किं? विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य। कथयति व्याख्याता ईदुदेदिति द्विवचनविशेषणत्वात् तदन्तविधिः। सम्यक्। अतः एव सूत्रार्थे पश्यन्तु, मूले पश्यन्तु, ईदुदेदन्तम् इति अर्थः कुतः लब्धः? अन्तम् इति तु सूत्रे नास्ति, परन्तु सः अर्थः तदन्तविधिसामर्थ्यात् लब्धः इत्यर्थः। अर्थात् ईदुदेदन्तम् अर्थात् कोऽर्थः? ईकारान्तम् ऊकारान्तम् एकारान्तं च इति तत्र अर्थः अस्माभिः ज्ञातव्यः। सम्यक्। अग्रे कथयति द्विवचनम् इत्यनेन तु
प्रत्ययत्वेपि न तदन्तं गृह्यते। नाम द्विवचनम् इति द्विवचनं किं भवति? कश्चन प्रत्ययः एव खलु भवति। अतः द्विवचनम् इत्यपि कस्यचित् विशेषणं भवितुम् अर्हति। द्विवचनम् इत्यस्य विशेषणं यदि ईदुदेत् इति, तर्हि द्विवचनम् इति पदमपि प्रत्ययादिकस्य कस्यचित् विशेषणं भवितुम् अर्हति। यथा सु इत्यस्य एकवचनसंज्ञा, औ इत्यस्य द्विवचनसंज्ञा, अपि च जस् इत्यस्य बहुवचनसंज्ञा, सु औ जस् इत्येतेषां प्रथमा विभक्तिः इत्यपि व्यवहारः। परन्तु तत्तत्प्रत्ययस्य वचनसंज्ञा अपि अस्ति। पाणिनिना स्वयमेव सा संज्ञा विहिता वर्तते, अग्रे पठिष्यते अस्माभिः। समीचीनं। तर्हि कथयति, द्विवचनम् इत्यनेन तु प्रत्ययत्वेपि न तदन्तं गृह्यते। नाम तस्य प्रत्ययत्वं वर्तते, तथापि तदन्तत्वं नैव गृह्यते। कुतः न गृह्यते इति नाम तत्र शङ्का एषा प्रचलति। नाम द्विवचनान्तम् इति कुतः इत्यपि कुतः न उच्येत? यथा द्विवचनम् अपि तदन्तविधिं प्राप्नोति इत्यर्थः। अतः द्विवचनान्तम् इत्यपि कुतः न उच्यते इति। तर्हि तत्र उच्यते न द्विवचनम् इत्यत्र तु तदन्तविधिः न भवति। कुतः न भवति? तत्र अस्ति कारणं। तत्र उच्यते, पश्यन्तु, पङ्क्तिं पुनः पश्यन्तु। द्विवचनम् इत्यनेन तु प्रत्ययत्वे अपि न तदन्तं गृह्यते। कुतः? तत्र उच्यते, संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति। वस्तुतः प्रकृते द्विवचनान्तम् इति यः अर्थः, सः अर्थः तदन्तविधिद्वारा, नाम येन विधिस्तदन्तस्य इत्यनेन न गृह्यते वस्तुतः। परन्तु तादृशी एका अन्या परिभाषा वर्तते। का? एतं विषयं भवन्तः शृण्वन्तु, यावत् शक्यम् अवगन्तुं प्रयासं कुर्वन्तु। अग्रे स्त्रीप्रत्ययप्रकरणे तस्याः परिभाषायाः अथवा किञ्चित् परिचयः अत्र शब्दाधिकारप्रकरणे अपि अस्माभिः प्राप्स्यते। किमस्ति तद्? प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति काचित् परिभाषा। प्रत्ययः यस्मात् विधीयते तदादेः तदन्तस्य ग्रहणं भवति इत्युच्यते। तर्हि द्विवचनमिति प्रत्ययः यदि, तर्हि यस्मात् सः विहितः भवति तदन्तस्य ग्रहणं भवति इति। तर्हि द्विवचनम् इति प्रत्ययः यदि, तर्हि तदेव उक्तवान्। किं? द्विवचनम् इत्यनेन तु प्रत्ययत्वेपि, नाम द्विवचनम् इत्यस्य प्रत्ययत्वम् अस्ति, तथापि तदन्तं तु अत्र नैव गृह्यते। कुतः? यतः तस्याः परिभाषा या अत्र तदन्तं ग्राहयितुं, तदन्तं नाम द्विवचनान्तं प्रत्ययं ग्राहयितुम् उद्युक्ता भवति या परिभाषा मया उक्ता, प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणं, तस्याः परिभाषायाः अपि एका अपवादपरिभाषा अस्ति। सा का? तत् कथयति, पश्यन्तु। संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति। नाम संज्ञाविधिः यत्र कर्तव्यः वर्तते, अत्र अस्माभिः संज्ञाविधिः कर्तव्यः वर्तते। का संज्ञा अत्र कर्तव्या वर्तते? प्रगृह्यसंज्ञा कर्तव्या वर्तते। अतः प्रगृह्यसंज्ञायां कर्तव्यायां प्रकृते प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति नास्ति। नाम द्विवचनमिति प्रत्ययस्य व्यवहारः वर्तते। अतः प्रत्ययग्रहणे तदन्ताः, नाम तदन्तस्य ग्रहणम् अत्र नैव कर्तव्यः, अन्यत्र भवति, परन्तु संज्ञाविधौ कर्तव्ये न भवति इति। अतः ईदुदेदन्तम् इत्यत्र तु, पुनः वदन्नस्मि, ईदुदेदन्तम् इत्यत्र तु येन विधिस्तदन्तस्य इत्यनेन विशेष्यविशेषणभावम् अवगत्य तदन्तविधिः भवति।
परन्तु द्विवचनम् इत्यत्र तु तदन्तविधिः न भवति। अत्र तदन्तविधिः विशेषविशेषणभावेन न, मया तथा पूर्वमुक्तं तत् परिष्कुर्वन्तु, तेन न, अपि तु एका अन्या परिभाषा अस्ति, या परिभाषा अग्रे पठिष्यते। का? प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति अन्या काचित् परिभाषा वर्तते, सा अग्रे पठिष्यते अस्माभिः। समीचीनम्। अतः तस्यास्तु परिभाषायाः तत्र अग्रे स्पष्टता भविष्यति, परन्तु सद्यः किञ्चित् श्रोष्यन्ति यदि, तावत्पर्यन्तम् इतोपि स्पष्टता भविष्यति। यतः तत्र शब्दाधिकारे तु सर्वादीनि सर्वनामानि इति सूत्रपठनवेलायां तु अस्य शब्दस्य तत्र क्षन्तव्यः संज्ञाविधौ एतद् संज्ञाविधौ प्रत्ययग्रहणं प्रत्ययग्रहणे तदन्तग्रहणं नास्ति, अथवा प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति या परिभाषा मया अधुनैव उक्ता, तस्याः परिभाषायाः तत्र तु परिचयः मूले एव भविष्यति, मूले एव चर्चा तत्र करिष्यते। पूर्णतया परिभाषायाः परिचयः अथवा पठनं स्त्रीप्रत्ययप्रकरणे भविष्यति। अतः किम् उक्तवान्? संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति तन्निषेधात्। अस्तु, एतावता श्रुत्वा पुनरपि अहं सरलतया समासेन च कथयामि यत् तदन्तविधिः नाम तदन्तस्य ग्रहणम् ईदुदेद् इत्यत्र एव, नाम ईकारान्तम् ऊकारान्तम् एकारान्तं च गृह्यते। द्विवचनविषये तु परिभाषाबलादपि तदन्तग्रहणं प्राप्तम् आसीत्, परन्तु तदपि न भवति। कुतः? यतः प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इति परिभाषायाः अपि अपवादपरिभाषा का, या व्याख्यात्रा अत्र उक्ता अस्ति। का? संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणं नास्ति इति परिभाषा उपतिष्ठते। सम्यक्। द्विवचनविषये तदन्तविचारः यदि नापि अवगतः अधुना, तर्हि चिन्तायाः या कापि आवश्यकता एव नास्ति। अत्र एतावत्तु बुद्धौ स्थापयन्तु, ईदुदेत् इत्यत्र ईदुदेदन्तम् इति ग्राह्यं, द्विवचन इत्यनेन तु द्विवचनान्तम् इति न ग्राह्यम् इति। अतः एव व्याख्यानसमये नाम सूत्रस्य सूत्रार्थकथनसमये ईदुदेदन्तं द्विवचनम् इत्युक्तं, न तु ईदुदेदन्तं द्विवचनान्तम् इति नोक्तवान्। अतः तत्र अस्ति कश्चन विशेषः, परन्तु तस्य विशेषस्य परिज्ञानाय भवद्भिः किञ्चित् अग्रिमाणि अपि प्रकरणानि तत्र पठनीयानि भविष्यन्ति। पश्चात् नूनमेव अयं विषयः भवतां स्फुटः भविष्यति। यदि भवन्तः अग्रे तत्र स्थलद्वयं वदामि, अधुनैव रिक्ते काले गत्वा सर्वादीनि सर्वनामानि इति सूत्रं पश्यन्तु। तत्र एका पङ्क्तिः लप्स्यते। डतरडतमौ प्रत्ययौ प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति। तत्र टिप्पण्यां लिखन्तु, पादटिप्पण्यां, यत् अत्र प्रत्ययग्रहणे तदन्ताः ग्राह्याः अर्थात् प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इत्यस्याः परिभाषायाः चर्चा अत्र क्रियमाणा वर्तते। अतः किञ्चित् स्पष्टता तत्र भविष्यति। तत्र एतस्य पृष्ठस्य सन्दर्भं यच्छन्तु, यत्र भवन्तः अधुना ईदुदेत् द्विवचनम् इति सूत्रं पठन्तः सन्ति। तर्हि तत्र श्रुत्वा अथवा तत्र पठित्वा मया पुनः ईदुदेत् इत्यत्र एकवारं दृष्टिः कर्तव्या अस्ति। तर्हि तेन किञ्चित् भवताम् अवगमनम् अत्र भविष्यति, काचित् स्पष्टता आगमिष्यति। द्वितीयं स्थलं कथयामि। स्त्रीप्रत्ययप्रकरणे तत्र एषा परिभाषा साक्षात् पठ्यते। का? प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तदन्तस्य ग्रहणम्। एतां परिभाषां पृष्ठे पुस्तकस्य परिशिष्टे परिभाषाणां सूचिः यत्र दत्ता भवति, तत्र एषा परिभाषा लप्स्यते। भवन्तः अन्विष्य सा परिभाषा कस्मिन् सूत्रे पठिता तत् सूत्रम् उद्घाट्य
तत्र स्त्रीप्रत्ययप्रकरणे तत्रापि अधुनैव पादटिप्पणीमेकां स्थापयन्तु यत् अस्माभिः अत्र एषा परिभाषा पठनीया एतां परिभाषां पठित्वा ईदूदेदित्यत्र व्याख्यायां यः विचारः प्रवृत्तः आसीत् तत्र एकवारं दृष्टिः कर्तव्या। एतेन आगते समुचिते पौर्वापर्यस्य स्थापनस्य काले भवताम् अयं श्रुतः विषयः तत्र पूर्णतया अवगतः भविष्यति। अत्रत्यः अपि विचारः स्पष्टः, तत्रत्यः अपि विचारः स्पष्टः भविष्यति। काचित् किञ्चन दार्ढ्यम् अस्माकम् उत्पन्नं भविष्यति। अपि च शास्त्रम् अग्रे अग्रे गच्छताम् अस्माकं सरलं भविष्यति। भवतु। तर्हि सूत्रार्थं समग्रं पश्यन्तु। किम् उक्तवान् मूले? ईदूदेदन्तम् अर्थात् ईकारान्तम् ऊकारान्तम् एकारान्तं कीदृशं द्विवचनं। नाम तत्र द्विवचनम् अपेक्षितम्। अयम् ईकारः द्विवचने एव अपेक्षितः। अयम् ऊ इति दीर्घः अपि द्विवचने एव अपेक्षितः। अयम् एत् इति अर्थात् ए इति वर्णः अपि द्विवचने एव अपेक्षितः। अतः तादृशस्य ईकारान्तस्य ऊकारान्तस्य एकारान्तस्य यः द्विवचनस्थः वर्तते, यत्र द्विवचनम् अस्ति, तस्य का संज्ञा भवति? प्रगृह्यसंज्ञा भवति। सम्यक्। प्रगृह्य इति शब्दः पारिभाषिकः शब्दः भवति पाणिनीयव्याकरणे। पूर्वकस्य उपसर्गपूर्वकात् ग्रह उपादाने इत्यस्मात् धातोः क्यपि सति प्रगृह्य इति रूपं सिद्ध्यति। विशेषेण वयम् अस्य रूपस्य सिद्धिविषये कृदन्तप्रकरणे ज्ञास्यामः। समीचीनम् इति सूत्रार्थः। इदानीम् उदाहरणोन्मुखाः भवामः। आदौ ईकारान्तस्य द्विवचनस्य उदाहरणं द्रक्ष्यामः। हरि एतौ। हरिशब्दं जानीमः, हरिशब्दस्य रूपाणि जानीमः। हरिः, हरी, हरयः। द्वितीयायां विभक्तौ हरिः, हरी, हरयः। प्रकृते प्रथमाविभक्तेः द्विवचनं गृहीतं, द्वितीयाविभक्तेः द्विवचनमपि गृहीतुं शक्यते, क्लेशो नास्ति। यतः प्रकृते यदुदाहरणं दत्तं हरि एतौ इति प्रथमाविभक्तौ अपि सम्भवति, पदद्वयमपि पुल्लिङ्गे, द्वितीयायां विभक्तौ अपि सम्भवति। अतः हरि एतौ। तर्हि अत्र पश्यन्तु, हरि किमस्ति अन्ते? ईकारः। ईदन्तम् अस्ति वा न वा? अस्ति। किं वचनम् अत्र इति चेत् द्विवचनम् अस्ति। अतः सूत्रेण प्रगृह्यसंज्ञा अस्य भवति। व्याख्याता कथयति, अत्र ईकारस्य परादिवत्व आश्रयणात् द्विवचनत्वम् इति। इदानीं बहु चतुरः व्याख्याता। सः पठितां व्यवस्थाम् इतोपि स्मारयन्नस्ति भवतां कृते। किं कथयति पश्यन्तु। आदौ सूत्रं स्मरन्तु। अन्तादिवच्च पठितमासीत् खलु? योऽयमेकादेशः सः पूर्वस्य आदिवत् परस्यान्तवत् स्यात्, पूर्वस्यान्तवत् परस्य आदिवत् स्यात् इति खलु उक्तम्? एवं खलु? तर्हि तत्र हरि इत्यत्र अपि एकादेशः कश्चन जातः अस्ति। प्रथमयोः पूर्वसवर्णः इत्यत्र पठिष्यते। पूर्वसवर्णदीर्घः अत्र जातः वर्तते। कथं यद्यपि विस्तरेण तु प्रक्रिया अग्रे पठिष्यते, परन्तु सद्यः मया उच्यते। हरि इति इकारान्तः शब्दः खलु? तस्मात् कः प्रत्ययः? औ प्रत्ययः, सु औजस्। सम्यक्। इदानीम् इ नाम पूर्वं यः वर्तते हरि इत्यत्र इ, परतः च यः वर्तते औ।
तयोः स्थाने दीर्घः एकादेशः भवति ई इति। नाम पूर्वं यः वर्तते तस्य सवर्णी दीर्घः उभयोः स्थाने भवति। अनयोः मध्ये पूर्ववर्णः कः? इ। तस्य दीर्घः कः? ई। सः अनयोः द्वयोः स्थाने भवति। अतः हरि इति। सम्यक्। इदानीं यः आदेशः कृतः ई इति, सः न तु इ अस्ति न च औ अस्ति, सः तु द्वयोः स्थाने आगतः कश्चन दीर्घवर्णः वर्तते। अतः अस्य हरि इति द्विवचने सिद्धस्य ईकारान्तत्वमस्ति अवगम्यते, परन्तु द्विवचनत्वं कथं भोः तत्र? यतः द्विवचनं कः आसीत्? औ। द्विवचने प्रत्ययः कः? औ। तस्य एव द्विवचनसंज्ञा। तर्हि औ इत्यस्य द्विवचनसंज्ञा ई इत्यस्य तु नास्ति इति चेत् योऽयमेकादेशः, कः एकादेशः? इ। औ अनयोः स्थाने इ इति यः एकादेशः, सः परस्य आदिवत् स्यात्। परः कः आसीत्? औ इति आसीत्, तस्य आदिवत् स्यात्, नाम औवत् स्यात् सः। अतः औ कः? औ द्विवचनम् अस्ति। अतः द्विवचनधर्मः परादिवद्भावेन अस्मिन् एकादेशे प्रविशति इत्यर्थः। अतः एव द्विवचनत्वं हरि इत्यस्य सम्पद्यते। यदि अन्तादिवच्च इति न स्यात् तर्हि द्विवचनत्वमपि अस्य सिद्धं नैव स्यात्। समीचीनम् इति अस्ति विशेषः। अस्तु, इतः अग्रे अस्ति अत्र अन्यः अपि विशेषः। तं विशेषम् अग्रिमपाठे कथयिष्यामः। अद्यतनपाठस्य तु तावत् अत्रैव वयम् उपसंहरणं कुर्मः। अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अत्सन्धिप्रकरणस्यास्य 59तमः पाठः अथवा 49 पाठः अथवा 49तमः पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।